क्षीरेणस्नापयामि वामात्याजस्वसनियतुते विश्वदस्ववृष्णीं धरावाजसंगते क्षीरेणस्नापयामि क्षीरस्नानान्तरे दध्नास्नापयामि दधिक्रावण्ण अकारशं जिष्णारस्वस्य वाचनः सुरभिनमुखाकरत प्रणआयोगं चतारुषद दध्नास्नापयामि तदिस्नानानन्तरे आज्जनस्नापयामि वां शुक्रमसि ज्योतिरसि तेजोसि देववत्स विद्युत्पुनाद वजत्रणपवित्रणमसो सूर्यसरश्मिः आज्जनस्नापयामि आज्यस्नानानन्तरे मधुस्नानान्तकृष्टमाणः वां मधुभातारुतायते मधुक्षतन्दवः माद्वेर्नस्तुन्तोषधीः मदनक्तमुदोषसे मधुवत्पार्थिवकं रचः मदुद्यौरस्त्रः पिता मधुमान्नो वनस्पतिः मधुमागुम् अस्तु सूर्यः माद्विर्गाः भवन्तु नः मधुमधुना स्नापयामि स्वादुक्पवस्य दिव्याय जन्मने हरिभ्यो नमः ओं स्वादुक्पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सहवेतुनाम्ने स्वादुर्मित्राय वरुणाय अदाभ्यः शर्करस्नानानि समर्पयामि हरिः ओं तदाभ्यो नमः हरिः ओं तदाभ्यो नमः तपलोरिस्नापयामि शुष्कवाणय अभिषेकपूजां दृष्टवाणः ओं खाध्यायनाय विद्महे कन्याकुमारी देवहे तन्नो दुर्गादेवी प्रचोदयात् हरिः ओं तदाभ्यो नमः हरिः ओं शुष्कफल अभिषेकस्नानानि समर्पयामि तपलोरिस्नापयामि हरिः ओं तदाभ्यो नमः याः फलनीर्याबलपुष्पयाश्च पुष्पणीं बृहस्पतिप्रसोदास्तनं चत्वगम्मसः फलोरिघ्नस्नापयामि याः फलनीर्याबलपुष्पयाश्च पुष्पणीं बृहस्पतिप्रसोदास्तनं चत्वगम्मसः फलोरिघ्नस्नापयामि ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो रुत्वाम् आद्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषालः यदन्नेनातिरोहति एतावानस्य महिमाम् अधोऽध्यायाभ्युश्च पूरुषः पादो अस्य विश्वाभूतानि प्रभादस्यामृतं दिवीं प्रभादोद्भवयत्पुरुषः पादोस्तेहाद्भवात् पुनः ततो विश्वं जग्रामत् शासनानशने अभिं तस्माद्विराधजायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चाद्भो विमतो पुरः यत्पुरुषेण अविशा देवाजज्ञमदन्धत असन्तो अस्यासीधाज्यम् ग्रीष्म यद्मस्तरब्दविः सप्तास्यासन् परिदयः त्रिसप्तत्वविदः कृताः देवाजज्ञं सम्भानाः अवध्वं पुरुषं वशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त स
साध्या ऋषयश्चये तस्माद्यज्ञाः सर्वऋतः ऋचः सामानि जग्निरे चन्धापुंस जग्निरे तस्माद्जाताजावयः यत्पुरुषं जगुः यदिदाव्यकल्पयन् मुखं यमस्य कौ बाहुः ताभूरो भाषायुक्तेते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरो तदस्य यद्वैष्टः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वरुजायत नाभ्यासिदन्तरिक्षं श्रेष्ठोऽद्यौ समवर्धतात् पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकाघुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पार्हे सर्वाणि रूपाणि विचिन्त्य धीरः नामानि कृत्वाभिविदं यदास्ते धाता प्रस्ताद्य मुदा जहर शक्रप्रविद्वामृतस्त्रतस्त्रः तमेवं विद्वान् हृदयः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानश्चन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतः पृथिवीरसात् विश्वकर्मणः समवर्धतादे तस्य त्वष्टा विदध्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्ताद् त्वमेवं विद्वान् मृत इह भवति नान्यः पन्था अयनाय विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अथायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां फलमिष्टन्ति वेदसः यो देवेभ्यो आतपतिं यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रध्रुवन् यस्तैवं ब्राह्मणो विद्यात् हरिः ॐ शान्तिः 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 हरिः ॐ सुदाभ्यो नमः विष्णोर्विष्णोर्विष्णुः आवो ज्येष्ठामयोगोस्तनभुर्जददातरः महेर्नाय चक्षुषे यो वशिवतमोरसः तस्य भाजयदनः हृदयैवमातरः तस्माभृङ्गमावव यशक्षया यजन्वतः आपोचयिताजनः ॐ गङ्गे कमले चैव गोदावरी सरस्वतीं नर्मदा सिन्धु कावेरी जलसुसनदीं गुरु हरिः ॐ तदाभ्यो नमः हरिः ॐ श्रीदेवाभ्यो नमः मङ्गलद्रव्याणि अभिषेकस्नानाञ्च गृह्यमाणाम् ॐ गन्धद्वारान्तरादर्शां नित्यपुष्टां गृहीषणीम् ईश्वरीकं सर्वभूतानां तमिहोपाह्वये श्रियं दिव्यपरिमलगन्धोदकस्नानानि समर्पयामि
हरि ओं तदाभ्यो नमः हरि ओं गन्धोदकस्नानानि समर्पयामि हरिद्रोदकस्नानानि च गृह्यमाणाः ॐ जातवेदसु नवामसुमराति च तोनिदहाति वेदः स नः पर्षतु दुर्गाणि विश्वानावे वसुन्धं दृतात्यग्निः तामग्निवर्णं तपसा ज्वलन्तीं वैरोचनीं कर्म बलजुष्टाम् दुर्गां देवीघं शरणमः प्रपद्ये सुतरसतरसे नमः अग्ने त्वं पारय नव्यो अस्मान् स्वस्ति दुरितानि दुर्गैश्वाम् ओश्च पृथ्वी बहुलाना पूर्वे भवातूकायतनया यशयोः विश्वानि नो दुर्गः जातवेदसिन्धन्ननावदृतात् वृषेम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं भोज्यपिततनूनाम् ऋतनाजितगं सह मानमुग्रमग्निगम्बुवेव परमत्तदस्ताद् स नः पर्षतु दुर्गाणि विश्वाक्षामद्देवो अतिदृताद्यग्निः प्रत्योषिकमिड्य अध्वरेशसनाश्च भूतनव्यसतत्सें स्वाञ्चाज्ञतनवं पिप्रयस्वास्मभ्यं च सौभागमयजस्व गोभिर्जुष्टमयजोनिषक्तं तवेन्द्रविष्णुरनुसन्धरेम नाकस्य पृष्ठमपि सम्भसा न वैष्णवीं लोकैहमाधयन्ताम् कात्यायनाय विद्महे कन्याकुमारी देवहे तन्नो दुर्गादेवी प्रचोदयात् हरि ओं दुर्गायै नमः हरि ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः दैरण्योदक पत्रोदक अक्षतोदक दूर्वोदक बिल्वोदक स्नानानि समर्पयामि हिरण्यगर्भगर्भस्थं ह्यमबीजं विभावसुम् अनंत पुण्य बलवद शांति प्रयश्च मे हरि ओं तदाभ्यो नमः ओम आपो ज्येष्ठामयो भूस्तन भूर्जददातनः महेरणाय चक्षुषे यो विश्वतमोरसः तस्य भाजयते अनः उषतेर्वमात्रः तस्मारङ्घमापुव यशक्षया यजन्वतः आपो जनिता जनः शुद्धोदकस्नानानि समर्पयामि तदाभ्यो नमः हरि ओं तदाभ्यो नमः हरि ओं श्री दुर्गायै नमः श्री शैलपुत्री देवताभ्यो नमः अनुग्रह आशीर्वाद कृपा कटाक्ष फल सिद्धिरस्तु मनोवांच फल सिद्धिरस्तु सकलिष्ट कार्यार्थ फल सिद्धिरस्तु